व्याख्या मुद्रां करसरसिजै पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतविशदैरंशभिप्लावयन्माम् आविर्भूयाद्दनघमहिमा मानसे वागधीशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतक्लेशनाशाय गोविन्दाय नमो नमः। संस्कृतशौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। मान्याः, साम्प्रतं महाभाष्यस्य षष्ठाध्यायस्य प्रथमपादस्य तत्रापि एकाचे द्वे प्रथमस्य इति सूत्रस्य व्याख्यानं चलति। अद्य एतस्य सूत्रस्य विषये यः विचारः चलति सः अस्ति अत्र यद्द्वित्वं तत्र द्विरुच्चारणरूपं द्विप्रयोगरूपं वा इति विचारः अत्र चलति। तस्मिन्नेव प्रकरणे अत्र विचारः प्रवर्तते। तत्र वार्तिकमस्ति स्थाने द्विर्वचने णिलोवचनं समुदायादेशत्वम् इत्युक्तमस्ति। यस्य विषये चिन्तनं पूर्वदिने सञ्जातमासीत्। तत्र कैयटः विचारयति प्राग् द्विर्वचनं भवति अर्थात् पूर्वं द्वित्वं भवति। कथं द्विर्वचनं यण अय अवायावौ एकादेशात् लोपोपधा लोप णिलोप की किनोः उत्वेभ्यः अर्थात् यण अय अव आय आव एकादेश इत्यस्मात् लोपोपधा लोपणिलोप किकिनो रुत्तेभ्यः पूर्वं भवति इति कथनं वर्तते। किञ्चित् वाक्यम् अथवा कृते पिणिलोपे द्विर्वचने ची इति रूपस्थानिवद्भावात् कृत प्रसंगित्वात् नित्यत्वात् पूर्वं द्विवचनं भवति। तच्च एकस्य टी शब्दस्य शब्दान्तरं समुदाय रूपम् आदेशः एवं भवति। एकस्य टी शब्दस्य स्थाने समुदाय रूपः आदेशः कश्चन भवति। तत्र णेः अभावात् तत्र यः टी यस्य स्थाने अत्र टी इति द्वित्वं भवति तत्र प्रथम यः अभ्यास संबंधी टी वर्तते तद्घटकः यः इकारः सः णी नास्ति। णेः अभावात् यदा णिरेव नास्ति तर्हि इकार लोप अप्रसंगः तस्य लोपस्य तत्र आवश्यकता एव नास्ति। प्रश्नः भवति भवतु नाम तत्र इकार लोपस्य अप्रसंगः टेरभावात् किन्तु स्थानिवद्भावात् तत्र णिग्रहणं भवितुमर्हति न वा इति प्रश्नः। न च स्थानिवद्भावात् णिग्रहणेन आदेशस्य ग्रहणं तर्हि तस्य णिलोपस्य प्रसंगः तु स्यादेव इति पुनः प्रश्नः आगतः। तदा उच्यते न दोषः तत्र यतो हि
स्थानोद्भावः तत्रैव भवति यस्मिन् स्थाने यः विधीयते तत् स्थाननिष्ठ धर्मस्यैव अतिदेशः आदेशे भवति। अत्र अयं यः द्वित्वरूपः आदेशः सः णेः स्थाने न भवति, अपितु एकाचः स्थाने भवति। एकजाकाचः भवति टी इति, एकाच भवति टी इति, न सौडी। अतः तत्र णिनिष्ठः यः धर्मः स न तत्र स्थानिभावेन न आनेतुं शक्यते। अतएव अत्र कैयटः प्रतिपादयति न हि अयं णेः आदेशः किं तर्हि समुदायस्य टी शब्दस्य अयम् आदेशः यत्र च द्वौ स्थानिवत्तेन शब्देन निर्दिष्टौ तथा एकः पूर्वपरयोः इति तत्रान्यतरेण आदेशस्य व्यपदेशः भवति। यत्र च द्वौ स्थानिवत्तेन शब्देन निर्दिष्टौ कश्चन तत्र अत्रापि जिज्ञासां कर्तुमर्हति। यतो टी इत्यत्र टी इति यः समुदायः तत्र णि अपि वर्तते, टकारोऽपि वर्तते, तर्हि णिनिष्ठा यः धर्मः स टी इत्यत्र आगच्छेत् इति कस्यचित् तर्कः। तदा उच्यते भवति एव, किन्तु कदा? यदा पूर्वपरयोः स्थानित्वेन तादृशः निर्देशः भवेत्। यथा एकः पूर्वपरयोः, एकादेशः पूर्वपरयोः स्थाने भवति इति अधिकारसूत्रं वर्तते। तदा यदा दीर्घः भवति, गुणः भवति, वृद्धिः भवति, पूर्वरूपः भवति, पूर्वरूपं भवति, पररूपं भवति, एते सर्वेपि आदेशाः पूर्वपरयोः स्थाने विहिताः इति कृत्वा पूर्वपरनिष्ठः यः धर्मः सः आदेशे आनेतुं शक्यते, किन्तु न अत्र। यतो हि अत्र उद्देश्यत्वेन टी इति न गृहीतः, एकाच टी इति गृहीतः वर्तते। अतः तन्निष्ठः यः नित्यधर्मः सः तत्र आदेशे टी टी इत्यत्र प्रथम टी इत्यस्थाने आगन्तुमर्हति। तत्र अन्यतरेण आदेशस्य व्यपदेशः भवति। यथा तत्र खट्वर्षः इत्यादि। यह तु समुदाये णिः अंतर्भूतत्वात् आदेशेन संबध्यते, न तु साक्षात् अयम् स्थानविद्भावस्य विषयः इति न वक्तुं शक्यते। अतः अत्र न कश्चन दोषः इत्येवं रूपेण सः दोषः मार्जितः णिलोपरूपः आचार्येण कैयटेन। अग्रे तावत् वार्तिकं भवति यच्च सन्न्यगन्तस्य दुर्वचने, यच्च सन्न्यगन्तस्य दुर्वचने चोद्यम तत् इहापि चोद्यम। अर्थात सन विषये सन्निगोहितत्वम् एवं यगंत विषये भी सन्निगोहितत्वम् भवति। तो सन्नंत विषये यगंत विषये दुर्वचनम यथा भवति तथैव अत्र णि विषये भी अत्र द्वित्वं स्यात्। किं पुनस्तत् सन्न्यगन्तस्य इति चेदशेः सनि अनिटः। यदा सन भवति यंग भवति तदा अश् धातोः तदा सन अनिटः भवति, तत्र इडागमः भवति। दीर्घकुत्व प्रसारण शत्वम् अधिकस्य दुर्वचनात्। तत्र दीर्घः कुत्वं संप्रसारणं शत्वम् एतत् सर्वम् अधिकस्य दुर्वचनत्वं तत्र भवति। आवृद्ध्यश्चोभ्यस्त विधि प्रतिषेधः। एवमेव आवृद्ध्यो अर्थात वृद्धि पर्यंत अभ्यस्त विधि प्रतिषेधः। अभ्यस्त संबंधः यः विधि तस्य प्रतिषेधः भवति। सन्न्यगाश्रये च समुदाय समुदायादेशत्वात् जलाश्रये
चाव्यपदेशः आमिश्रत्वात्। यदा सन्नन्त शब्दः यङन्त शब्दः तत्र संज्ञकाश्रये समुदायस्य समुदायादेशत्वात्, समुदायस्य स्थाने समुदायादेशः भवति। झलाश्रये च अव्यपदेशः, जलाशये अर्थात जलाश्रयं यत् कार्यं भवति तस्य अव्यपदेशः अव्यवहारः कथम् आमिश्रत्वात् इति तत्र प्रतिपादितमस्ति। अत्र कैयटः अशेः संज्ञनिट इति विषये कथयति। संज्ञगोः इत्यत्र व्याख्यास्यते। संज्ञगोः इति सूत्र विषये कथम अश इति अनिटः भवति इति विषये तत्र व्याख्यानं वर्तते। अर्थात चिचीषत इत्यादि समुदायस्य आदेशत्वेन समूहाद् द्वितीये कृते सनि परे अजन्ताङ्गस्य दीर्घः न स्यात् चिचीषत इत्यत्र इति अदोषः इति भवति। एवं रूपेण नागेशः अत्र व्याख्याति। अतः अत्र ये दोषाः दत्ताः वर्तन्ते आदेश विषये, तान् दोषान् मनसि निधाय अत्र वदति भाष्यकारः अस्तु तर्हि द्विप्रयोगः द्विवचनम्। अर्थात आदेश रूपः न भवति, दुष्प्रयोग रूपः भवति द्विवचनम् इति सिद्धान्ततया वक्ति भाष्यकारः। तत्र आक्षिपति तत्र कात्यायनः सः कथयति द्विः प्रयोग इति चेत् णकार शकारादेशादेः एत्ववचनं लिटि। द्विः प्रयोगः इति चेत् णकार शकारादेशादेः यत्र णत्वं भवति षत्वं भवति तत्र णकार शकारादेशाः ते कथयन्ति। णकार शकारादेशात् देहे एत्वं लिटि वक्तव्यम्। अर्थात एत्वं तत्र लिटि एत्वं भवति। यथा नम धातुः वर्तते, न नाम नेमतुः नेमुः इति भवति। एवं सह मर्षणे इति धातु वर्तते, सेहे सेहाते सेहरे यत्र अभ्यास लोप एत्वादिकार्यं यदा वर्तते। अनादेशः इति प्रतिषेधः प्राप्नोति। अत्र अनादेशे इति प्रतिषेधः प्राप्नोति। स्थाने पुनः द्विवचने सति समुदायस्य समुदायादेशः तत्र संप्रमुग्धत्वात् प्रकृति प्रत्ययस्य नष्टः सह आदेशादिर्भवति। एवं रूपेण अत्र प्रतिपादयति भाष्यकारः। अर्थात यदा द्विप्रयोगः उच्यते तदा णकार शकारादेशादेः एत्वं लिटि वक्तव्यं। नेमतुः नेमो इत्यादि लिटि एत्वं वक्तव्यं भवति। अनादेशादेः इति प्रतिषेधः स्यात् लिट् धातुरनभ्यासस्य इत्यत्र तत्र एत्व विषयकं यत् कार्यं वर्तते तस्मिन् विषये उच्यते यत् अनादेशे इति प्रतिषेधः भवति। कथम अनादेशे इति प्रतिषेधः भवति तावत् अत्र विचारणीयमस्ति। उच्यते तावत् अत्र सूत्रमस्ति यः एताभ्यास लोपादिकारकं कार्य करोति तद्विषये तत्र प्रतिपादितं वर्तते। यत् अत एक हल मध्ये अनादेशादेर लिटि। अत एक हल मध्ये अनादेशादेर लिटि इति सूत्रे अनादेशे इत्युक्तं वर्तते। अतः अत्र अनादेशे इति कथनात्
अत्र प्रवृत्तिर्न भवितुमर्हति इति कथनस्य आशयः। अतः अत्र अनादेशे इति प्रतिषेधः प्राप्नोति द्विप्रयोग इति पक्षे। स्थाने पुनः द्विवचने से समुदायादेशः तत्र संप्रमुग्धत्वात् प्रकृति प्रत्ययस्य नष्टः सः आदेशादिर्भवति इति प्रतिपादितम्। अत्र तात्पर्यम् एवमस्ति, णोनः इति सूत्रेण णम् इत्यत्र नकारस्य णत्वं भवति। इत धातुः अयम् आदेशादिर्भवति। ततः द्विप्रयोगः अपि आदेशादित्वं न व्यावर्तते। तदं स्थाने द्विर्वचने शब्दान्तरत्वात् आदेशात् इत्वाभावः आदेशादि व्यपदेशस्य च अत्र अलाश्रयत्वात् स्थानिवत्वाभावोऽपि भवति इति अत्र प्रतिपादितवान् कैयटोपि। उच्यते अत्र यत् भाष्यकारः कथयति संप्रमुग्धत्वात् प्रकृति प्रत्ययस्य नष्टः सः आदेशादिः भवति। अत्र संप्रमुग्धत्वात् प्रकृति प्रत्ययस्य इत्यस्य किं तात्पर्यम्? अर्थात अत्र तात्पर्यम् इत्थम् अस्ति यत् यदा तत्र स्थाने दुर्वचनं भवति तदा तत्र आदेशस्य सत्वात् प्रकृति प्रत्ययस्य ज्ञानं तथा न भवति इति कृत्वा संप्रमुग्धत्वात् प्रकृति प्रत्ययस्य नष्टः सा आदेशादिर्भवति इत्युक्तम् अस्ति। भाष्यकारः कथयति भवतु नाम तर्हि द्विप्रयोगोऽपि द्विर्वचने सति न दोषः। द्विर्वचने सति द्विप्रयोगेऽपि न दोषः भवति। कथं न भवति? वक्षत्तत लिट् ग्रहणस्य प्रयोजनम्। लिट् यः आदेशादिः तदादेर्न अतैकर्मदादेशादिर् लिट् इति सूत्रस्य तत्र व्याख्यानं यदा क्रियते तदा अग्रे एतत् सूत्रं व्याख्यातं वर्तते अस्मिन्नेव अध्याये चतुर्थपादे। तत्र भाष्यकारेण प्रतिपादितमस्ति किं प्रति लिट् यः आदेशादिः तदादेर्न, लिट् परे यः आदेशादिः तदादेः कार्यं न भवति इत्यर्थः। अर्थात् सत्वनत्वयोः अनिमित्तिकत्वात् लिण्निमित्तत्वाभावः तत्र वर्तते। अग्रे तावत् पुनः अत्र विचारः भवति इड् वचनं च यङ् लोपे इति वार्तिकमस्ति। इट् च यङ् लोपे वक्तव्यः। यङ् लोपे इट् वक्तव्यः। यथा बे भिदिता बे भिदितुम् भिदिर्द्वैधिकरण इति धातुः तस्मात् यङ् भवति। अतिशयेन भिनत्ति पुनर्पुनर्वा भिनत्ति इति विग्रहे भिद धातोः यङ् सति द्वितीयाभ्यासादिकार्ये बे भिद इति भवति। बेविधि इत्यत्र यङः लोपस्य सत्वात् शेषात् कर्तरि परस्मैपदमिति परस्मैपदं भवति। तत्रापि लुट् लकारः प्रथम पुरुषैक वचने तिप् प्रत्ययः तस्य स्थाने तास् इति तत्र क्षम्यतां तत्र ति इत्यस्य सार्धातुक संज्ञायां जातायां शतासि लृटोः इति सूत्रेण अत्र शपं प्रबाध्य तास् विकरण प्रत्ययः
तस्य अर्धातुकत्वात् अत्र इडागमः भवति। अतएव अत्र उक्तम् इट् च यङ्लोपे वक्तव्यः। एवमेव तस्मात् एव बेभिद इति यङ्लुगन्तात् धातोः यदा तुमुन् प्रत्ययः तदापि इडागमः प्राप्नोति, इडागमः भवति। तेन बेभिदिता बेभिदितुम् इत्यादि रूपं जायते। अथवा बेभिदिता इत्यत्र बेभिद इति यङ्लुगन्तात् धातोः अत्र त्रिच् प्रत्ययः, त्रिच् प्रत्यय कृते सति तस्य अर्धातुकत्वात् इडागमः भवति। तेन बेभिदिता बेभिदितारो बेभिदितारः इत्यादि रूपाणि सन्ति। तो एवं अत्र इडागमस्य प्राप्तः भवति। किन्तु तस्य इडागमस्य अत्र प्रतिषेधः स्यात्। एकाच उपदेशेन उदात्तात् इति सूत्रेण अत्र इट् प्रतिषेधः प्राप्नोति। कदा? यदा द्विः प्रयोगः क्रियते। स्थाने दुर्वचने सति समुदायस्य समुदाय आदेशः तत्र संप्रमुग्धत्वात् प्रकृति प्रत्यय नष्टः स भवति, स एकाच उपदेशे अनुदात्तः। यदा अत्र स्थाने दुर्वचने अर्थात तस्य स्थाने द्वित्वा रूपः आदेशः भवति इति स्वीक्रियते तर्हि समुदायस्य समुदायः आदेशः तत्र संप्रमुग्धत्वात् तद्रूपेण प्रतीत्यभावात् अत्र प्रकृति प्रत्ययस्य नष्टः स भवति, स एकाच भवति। तो एकाच उपदेशे सः अनुदात्तः, एकादेशो अनुदात्तः इति सूत्रेण उपदेशः तत्र भवति। अत्र एवं रूपेण यत् उक्तं वर्तते तदा उच्यते एतस्य समाधानतया भाष्यकारः वदति द्विः प्रयोगे चापि द्विर्वचने न दोषः। भवान् कथयति तस्य दोषस्य परिहारः स्थाने द्विर्वचने इति पक्षे भवितुमर्हति। भाष्यकारः कथयति द्विः प्रयोग पक्षेपि न कश्चन दोषः, द्विः प्रयोग पक्षेपि द्विर्वचने न दोषः भवति। एकाच ग्रहणेन अंगम विशेषयिष्यामः। एकाचः अंगात् एवं रूपेण स्यात्। एकाचः अंगात् प्रथमस्य, एकाचः प्रथमस्य द्वे स्तः। अत्र अंगात् इति विशेषणं स्यात्। प्रश्नः भवति ननु च एकैकम् अत्र अंगम्। समुदाय या वाक्य परिसमाप्ति तस्य अंग संज्ञा भविष्यति। ननु च एकैकम् अत्र अंगम्, अत्र अंगम् एकम् एव वर्तते। तेन अर्थः क्या स्यात्? एकाचः अंगात् इति। ननु च एकैकम् अत्र अंगम्। समुदाय या वाक्य परिसमाप्ति तस्य अंग संज्ञा भविष्यति। समुदाय यदा वाक्य परिसमाप्ति तस्य अंग संज्ञा भवति। कुत एतत्? शास्त्राहानेः। अर्थात एवं ही शास्त्रम अहीनम भवति। किम तात्पर्यम् एतस्य? अर्थात शास्त्रस्य यत्र प्रवृत्तिर्भवति, शास्त्रम चरितार्थम भवति, तत्र शास्त्रम अहीनम भवति। यत्र शास्त्रम न प्रवर्तते तदा शास्त्रम हीनम भवति। अर्थात तस्य विधेय वाक्य से यह उपलभः तस्य अचरितार्थः भवति इत्यर्थः। अत्र किं भवति? उपदेश ग्रहणेन अनुदात्तः एव विशेष्यते न तु एकाच। तु उपदेशे यः एकाच सः अनुदात्तः भवति इति रूपेण तत्र एकाच उद्देशेन उदात्तात् इति व्याख्यातमस्ति। आवृत्ति संख्या च एतत् द्व्यजंगम भवति, न एकाच भवति। अत्र यत् भाष्यकारेण कथितं ननु च एकैकम् अत्र अंगम्, एतस्य किं तात्पर्यम्? अर्थात एकम
एव द्वि उच्यते इति एकम एकस्माद् यः प्रत्ययविधिः सः अपरस्मादपि इति द्वे अंगे भवतः। अर्थात यस्य एकाचः अंगस्य द्वित्वं भवति साद्यः तत्र प्रत्ययविधिः सः अपरस्मादपि द्वे अंगे भवतः, द्वे अंग भवतः द्वित्वासत्ता। तत्र परम यत् एकाजांगम तदाश्रयः इट प्रतिषेधः प्राप्नोति। तत्र परम यत् एकाच अंगम तदाश्रयः यः इट प्रतिषेधः इडागमस्य प्रतिषेधः तः स प्राप्नोति। आवृत्ति संख्याश्रया च एकैकम इति वीप्सा। अत्र एकैकम इति कथं कथितं वर्तते। तो वीप्सार्थे अत्र द्वित्वं वर्तते। तो आवृत्ति संख्याश्रया च एकैकम इति वीप्सा। अत्र यद् भाष्य ग्रंथे आगतम अस्ति यत् समुदाय या वाक्य परिसमाप्ति तया अंग संज्ञा भविष्यति इति भाष्य पंक्ति वर्तते। तद् विषये कैयटः कथयति एकैव अंग संज्ञा समुदायस्य न तु पृथक् अवयवयोः। अंग संज्ञा समुदायस्य भी भवति, पृथक् अवयवयोः न भवति। समुदायस्य प्राधान्यात् प्रधाने कार्य संप्रत्ययात् समुदाय व्यवहारोपि आवृत्ति संख्याश्रयः भवति इत्येव रूपेण अत्र समाहितवान् कैयटः। अत्र यत् कथनं वर्तते कैयटस्य, किं कथनमस्ति? अत्र तत्र एकस्मात् अपरस्मात् इति पदम् आगतम्। एकस्मात् इत्यस्य एकस्मात् समुदायात्, अपरस्मात् अर्थात् अवयवात् इति तत्र तात्पर्यं वर्तते। अर्थात् तस्य अंगसंज्ञा भवति प्रत्यय विधान अवधित्वात् तत्र अल्लोप यलोपयोः कृतयोः एकदेश विकृतनायेन विधि इत्यस्यापि अंगत्वं भवति। एवं च उपदेशे अनुदात्तादेश विकृत न्यायेन लोक दृष्टांत मूलकेन एकाचः विहितत्व बुद्धिरपि त्रिचो अस्तेव इति इतः प्रतिषेधः अत्र स्यादित्यर्थः एवं रूपेण अत्र प्रतिपादितवान् नागेशः। अत्रैव भाष्यकारः अग्रेपि विचारेण कथयति इट् दीर्घ प्रतिषेधश्च, इटः दीर्घत्वश्च प्रतिषेधः वक्तव्यः। जरी गृहीता जरी गृहीतुम्, अत्रापि तथैव। अत्र ग्रह धातुः वर्तते, तस्मात् यगलुगन्तम्। तत्र यगलुगन्तात् जरी गृह इत्यस्मात् धातोः त्रिच प्रत्ययः अपि च तुमुन् प्रत्ययः, तेन जरी गृहीता जरी गृहीतुम् इति रूपं साधितम्। गृहो लिट् दीर्घा इति सूत्रेण अत्र दीर्घत्वं प्राप्नोति कदा यदा दुःप्रयोगः इति वयं स्वीकुर्मः। यदा च स्थाने द्विर्वचनपक्षः तदा समुदायः आदेशः तत्र
संप्रमुग्धत्वात् प्रकृति प्रत्ययस्य नष्टः ग्रहिः इति तस्मात् कार्यं न भवति प्रकृति प्रत्ययस्य अज्ञानात् इत्युक्तवान् इति अयमपि दोषः कश्चन कात्यायनेन उत्थापितः तस्य समाधानं वदति भाष्यकारः द्विप्रयोगे चापि द्विर्वचने न दोषः द्विर्वचन विषये द्विप्रयोगः स्वीक्रियते स्थाने द्विर्वचनं नैव स्वीक्रियते तत्रापि कश्चन दोषः नास्ति अत्र ग्रहधातोः अङ्गं विशेषयिष्यामः ग्रहेः अङ्गात् अर्थात् अंगसंज्ञकात् ग्रहधातोः एव रूपेण अर्थः भविष्यति प्रश्नः भवति ननु चैकमपि अत्र अङ्गं तथात् प्रत्येकम् अङ्गं भवति तदा उच्यते समुदाये या वाक्य परिसमाप्ति तया अंग संज्ञा भविष्यति अर्थात समुदाये वाक्य परिसमाप्ति भवति न तु तदेक देशे इति कृत्वा यस् समुदायः प्रकृति प्रत्यय विशिष्टः वर्तते तस्यैव अत्र ग्रहणं भविष्यति नान्यथा कथम अत्र एवं भवति कुत एतत् उच्यते शास्त्राहाने एवं कृत्वा शास्त्रम् अहीनं भवति तात्पर्यं किं वर्तते अत्र एकदेशे विकृत न्यायनेन ग्रह इति धातुना यङ्लुगन्तस्य जरि गृह इत्यस्य ग्रहणं भवति तस्यापि अत्र अंगसंज्ञा स्यात् न कश्चन दोषः इति तात्पर्यम् अतः अत्र द्विप्रयोगपक्षेऽपि न कश्चन दोषः इति समाहितवान् भाष्यकारः तो एवं रीत्या एतस्य सूत्रस्य अपरमपि व्याख्यानं वर्तते समयाभावात् अत्र विरम्यते तत्र अवशिष्टं यद् व्याख्यानं तत् पुनः अपरदिने तस्य विषये वयं विचारं करिष्यामः अद्य अत्र विरम्यते सर्वेभ्यो नमः जयतु संस्कृतं जयतु भारतम्।